अन्येन आगतः किंचित कालानन्तरम्। अच्छा अच्छा श्रोतु। ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरुगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे प्रणमामि श्रीचरण। नारायण नारायण। श्रुतिः उपनिषत् इति विचारणीयम् प्रतिपादकम् एवं विधस्य परब्रह्मणः प्रतिपादकम् उपनिषद शास्त्रं विचारणीयम्। अत्र ब्रह्मविचारः वेदान्ताध्ययनं वेदाध्ययनं तत्र विधिः इत्यत्र भेदः वर्तते। वेदाध्ययनं वेदश्रवणं श्रवणम् अत्र श्रीकण्ठाचार्य मतेऽपि श्रवणं शास्त्रस्य ब्रह्मात्मैक्ये यद्वा अद्वैते परब्रह्मणि तात्पर्यम् अस्ति इति अस्य श्रवणम् इति दृढनिश्चयः श्रुतिषडलिङ्ग विधौ उपनिषदर्थं निश्चित्य महातात्पर्यं विनिश्चित्य एव भवति श्रवणम्। अतएव उपनिषद् इति पदं परब्रह्मणः उक्तलक्षणस्य परब्रह्मणः प्रतिपादकम् उपनिषत् शास्त्रं विचारणीयम्। अत्र यः मीमांसितम् आसीत् तद्विष्णोः परमं पदम् इत्यस्मिन् विष्णुपदे पदम् इति विष्णुः भवितुं नार्हति। विष्णोः पदम् इति तत्र यत् केषाञ्चित् मते यदि रामसलायिजी अद्य न आगतः अत्र षष्ठी औपचारिकी वर्तते राहो शिर इत्यादिवत् विष्णुरेव पदम्। किन्तु तत्र मन्त्रस्य उत्तरार्धेन विरोधः समायाति। उत्तरार्धेन विरोधः समायाति। तद्विप्रासो विपन्यवो जागरिवांसः समिन्धते विष्णोर्यत् परमं पदम्। तत्र समिन्धते विष्णोर्यत् परमं पदम् इति यत् इत्यनेन विष्णोः इति अत्र षष्ठी स्पष्टतया प्रतिभाति। यत् परमं पदं विष्णुना यत् परमं पदं विष्णोः यत् परमं पदं विष्णुरेव इति मंत्रार्धेन सम्यक् निर्णीयते। अत्र पंचम्यन्तं पदं परमशब्दोत्कर्षप्रतियोगी समर्पकत्वम् येनाक्षरं पुरुषं वेद इत्यादिभिः बहुभिः तथापि सर्वोपनिषदशास्त्रं कथं शिवस्य प्रतिपादकम् अत्र वादी प्रत्यवस्थितः सर्वम् उपनिषदशास्त्रं कथं शिवस्य प्रतिपादकं येन सकलवेदान्ततात्पर्यावधारणरूपं श्रवणं शिवविषयं भवेत्। कथं वेदेषु तु सर्वेषां क्वचित् हिरण्यगर्भः समवर्तताग्रे परमजज्ञानं प्रथमं पुरस्तात् क्वचित् तु नारायणः
परब्रह्म नारायणः तत्र नारायण परं ब्रह्म क्वचित् पुरुषं तन्तोपनिषदं पुरुषं पृच्छामि इत्यादिवत् बहुविधानां देवानां देवतानां च मुख्यत्वं प्रतिपादितं शिवविषयमेव कथं तावत् तथापि तान्यपि विचार्यमाणानि तात्पर्यरहस्यं शिव एव समर्पयन्ति पुरा एकवारम् अस्य प्रकरणं पुरापि आगतः तत्र प्रोक्तमासीत् यत् एतेषां तात्पर्यं कार्यब्रह्मविषयं वर्तते हिरण्यगर्भ इत्यादिषु यद् ब्रह्मपदस्य अनुवृत्तिः ब्रह्मपदः कार्यब्रह्मपरः न तु परब्रह्मपदः अतएव अत्र पुरा भगवतः शिवस्य लक्षणानि उक्त्वा तदनन्तरं किं प्रोक्तं परब्रह्मणः शिवस्य शिवविषये परब्रह्म अन्यविषये केवलं ब्रह्म अर्थात् कार्यब्रह्म एव तथापि तान्यपि विचार्यमाणानि तात्पर्यरहस्यं शिवे समर्पयन्ति अतएव वेदेषु वेदान्तेषु पुराणादिषु च अन्यविषयत्वेन अत्र येषां शिवार्गमणिदीपिकाकारस्य मदमेतत् यत् सर्वेषां महाभारतस्यापि परमं तात्पर्यं शिवे वर्तते तत्र विष्णोरपि आराध्यत्वात् विष्णुना अपि शिवः आराधितः इति कृत्वा शिवस्य एव परमत्वं साधितम् अनेन विदुषा सकल निगमागम सारस्य निधानस्य पुनः कीदृशः परब्रह्मणः अचय अग्रे वक्ष्यति सामरस्यं सर्वेषां वेदान्तानां तात्पर्येण ऐककण्ठ्यम् अत्र सामरस्यम् इत्यस्य परिभाषा रस्ये साम्यता यद्भवति सर्वेषां वेदान्तानाम् ऐककण्ठ्यम् एककण्ठ्यं कण्ठीरवेण एकस्मिन् एव परशिवे तात्पर्यावसानम् इति सामरस्यं ननु तथापि शिवः सूत्रगत ब्रह्मशब्दविषयो भवितुं नार्हति ह्यः अस्माभिः ह्यः पठितमासीत् सत्यं कार्यभूतो हिरण्यगर्भोऽपि श्रुतिप्रयोगात् ब्रह्म ये ह्यः अधीतम् ओंकार प्रलयः अद्य किमासीत् तन्नियोगरूपचोदनालक्षणस्य अच्छा इदानीं श्रुति उपनिषद प्रतिपाद्यः तस्य परब्रह्मणः प्रतिपादक उपनिषत् शास्त्रं विचारणीयम् भगवतः परमेश्वरस्य एव ब्रह्म पंचकृत्यपरायणत्वमपि साधितं भवः शिवः रुद्रः इत्यादिभिः जगज्जन्मादि हेतुत्वं पश्चात् निग्रहानुग्रहकारित्वम् अपि साधितं कथं स्पष्टं जातम् शिवस्तु परं ब्रह्म तन्नियोगरूपचोदनालक्षणस्य तदाराधन विशेष साधन रूपस्य तृतीयाध्याये भिन्नानां कर्मणां श्रुतिलिङ्गादिभिः एतावता भगवतो धर्मस्य आदौ धर्मविचारः यस्य अनन्तरम् उपनिषत् प्रोक्तं श्रुति द्वारा यस्य ब्रह्मणः परब्रह्मणः विचारः कर्तव्यं तस्य पूर्वं किं भवितव्यम् इति धर्मविचारः अत्र अपेक्षते श्रीकण्ठभाष्ये अथ शब्दस्य धर्मविचारानन्तर्यम् अपेक्षते कीदृशः स धर्मः भगवतो धर्मस्य अत्र परम प्रबोधन साधनस्य निखिल पुरुषार्थरत्नाकरस्य परम प्रबोधन साधनस्य भगवतो धर्मस्य अत्र धर्मस्य चतुर्विध लक्षण रूप तन्नियोग रूप चोदना लक्षणस्य तदाराधन विशेष साधन रूपस्य ये श्रूयतां तदाराधन नियोग रूप चोदना लक्षणस्य चोदना लक्षणोतो धर्मः
लक्षणो धर्म तदाराधन विशेष साधन रूपस्य तदाराधन तत्तदर्थवाद प्रकाशित प्राशस्त्य विलासस्य श्रुत्यादि संपादित सकलांग पुंखितस्य स्वप्रमाणानुगुण स्मृति इतिहास पुराणा अभियुक्त सूक्ति संदर्भकृत उपब्रह्मणस्य विधि निषेध एतावता ये प्राशस्त्य विलास पर्यन्तं श्रुत्यादि संपादितं तदनन्तरं सकलांग पुंखितस्य स्वप्रमाणानुगुण तदनन्तरं वेदार्थम उपब्रह्मयेत इतिहास पुराणाभ्यां वेदार्थम उपब्रह्मयेत इति नयेन स्वप्रमाणानुगुण स्मृति इतिहास पुराणादि पुराण अभियुक्त सूक्ति संदर्भकृत उपब्रह्मणस्य उपब्रह्मणं वेदार्थम उपब्रह्मयेत अत्र वेदानुगुण्येन स्वप्रमाणानुगुण श्रुति प्रमाण आनुकूल्येन स्मृति इतिहास पुराणादीनामपि और अभियुक्त सूक्ति अत्र अभियुक्त सूक्ति इत्यनेन आप्तवचनं भवति वेद व्यतिरिक्ते तदनुगुण्यं अभियुक्तानां यत् अभियुक्त सूक्तिः भवति अभियुक्त सूक्तिः नाम गुरुपरंपरातः यत् प्राप्यते तत्संदर्भकृत उपब्रह्मणस्य धर्मः अभियुक्त सूक्ति श्रुति स्मृति इतिहास पुराणाभियुक्त अग्रे वक्ष्यति पुरा विवादः आसीत् स्वाध्यायोऽध्येतव्यः 8 वर्षं ब्राह्मणमुपनयीत तं वेदम् अध्यापयेत पश्चात् स्वाध्याय विधिना तत् अक्षरग्रहणम् अर्थग्रहणं विचारः पूजित विचारः तदनन्तरम् अनुष्ठानादिकम् इत्येव क्रमः स्वीकृतम् आसीत् न वा आसीत् इदानीं तत्र अविधिना यदि क्रियते तस्य निषेधः आसीत् अविधिपूर्वकं तो एकस्मिन् शाखायाम् उपनीतः यदि अन्य शाखीयानामपि अध्ययनं कुर्यात् चेत् तत् समावर्तनानन्तरं तर्हि वराहपुराणादिषु वराहकल्पे पृथिवेदोपनयनं भवति सर्वादौ ऋग्वेदे उपनीयन्ते तदनन्तरं यजुर्वेदे तदनन्तरं सामवेदे तदनन्तरं अथर्ववेदे एवं चतुर्विधम् उपनयनं भवति एकैकं कृत्वा तत्तत् तेषां साङ्गोपाङ्गाध्ययने प्रतिवेद शाखा प्रातिशाख्यं तत् स्वीकृतं यत् केनापि एकेन मुमुक्षुणा एतावता अध्येतुं न शक्यते तत् मन्ये वादिना आशङ्कितं तथापि एकान्ततः न असत्कृतम् वेदे तत्र वेदार्थमात्रे ग्रहणम् इति विषये विवादः आसीत् पुराणादिषु तु ब्राह्मण तत्र श्रावये चतुरो वर्णान् कृत्वा ब्राह्मणम् अग्रतः तत्र विवादः आसीत् अर्थज्ञाने यदि अक्षरग्रहणमन्तरेण अपि अर्थज्ञानं सम्भवति लिखितं विलोक्य कश्चित् उपदृष्टा उपदृष्टा पुरुषेण आदिष्टः स तु अस्मिन् ग्रन्थे किं वर्तते किम् अस्य तात्पर्यम् इति तत् भाषायां अन्यथा वा यदि ज्ञापयेत् अर्थज्ञानं तर्हि अपि भवति तदानीमपि भवति तदानीमेभ्यः ये अस्य शिवार्कमणिदीपिकाकारेण तन्न स्वीकृतं तत्र क्रमनियमः एवमेव आसीत् किन्तु तत् एकान् न भवति कस्यापि तन्न प्रतिज्ञातं केषाञ्चिदेव भवति अत्र अग्रे अस्मिन्नेव किं विशेषानुग्रहश्च इति वर्तते विशेषानुग्रहश्च तर्हि अग्रे विशेषानुग्रहश्च
कि संस्कार परामर्शात् तदभावाभिलापात् च इत्यस्मिन्नपि तत्र अध्ययनादिकं स्वाध्यायानन्तर्यं यावत्तु सर्वत्र सामान्यं, किन्तु स्वाध्याये अत्र भेदः। केवलं वेदशाखा परिमितं एव स्वाध्यायं भवति इति मुख्यः पक्षः। वैकल्पिकेन अग्रे वक्ष्यति स्वप्रमाणानुगुणस्मृति इतिहास पुराणाभियुक्त सूक्ति संदर्भकृत उपब्रह्मणस्य स्वप्रमाणानुगुण स्मृति इतिहास पुराणाभियुक्त सूक्ति संदर्भकृत ये सूक्ति अभियुक्त सूक्ति ही अत्र अधिकम्। स्मृतयः स्मृतयः इतिहास पुराण तदनुगुण किन्तु स्वप्रमाणानुगुण इति तु इति यावत्तु सामान्यं वेदानुकूल्यं वेद प्रामाण्य वेदानुकूलं वेदानुकूल स्मृति श्रुति स्मृति इतिहास पुराण अभियुक्त सूक्ति अभियुक्त सूक्तयः भवन्ति। छत्तम पड़ा दे आशु तो उपब्रह्मणस्य ಒಂದು ಆರಂಭಿಸಿ ये किञ्चित् विच्छिन्नं जातं। धर्मस्य लक्षणानि स्रोतांसि प्रतिपादितानि श्रुत्यादि संपादित सकल अंगपुंखितस्य स्वप्रमाणानुगुण स्वप्रमाणं वेदैव तदनुगुण स्मृति इतिहास पुराणाभियुक्त सूक्ति संदर्भकृत उपब्रह्मणस्य एतावता वेदस्य अस्मिन् विषये प्रमाणानाम् उल्लेखः जातः। इदानीं धर्मस्य स्वरूपः कीदृशम् इति यस्य विचारणीयः धर्मः सधर्मः कीदृशः इति अग्रिमे अस्मिन् पंक्त्याम् उच्यते। मम ध्वनिः आयाति? आयाति। अतिरिक्त ध्वनिः वर्तते। इदानीं स्थगिता।
हाँ। अच्छा, ये आप सभी को- द्वितीया धनी अवगत हाँ। पंचस्रोतांसि न एता ब्रह्मणः गो ब्रह्मणस्य धर्मस्य धर्मस्य विचार स्रोतांसि श्रुति इत्यादीनि श्रुति स्मृति इतिहास पुराण अभियुक्त सूक्ति संदर्भकृत उपब्रह्मणस्य वेद वेदानां वेदस्य उपब्रह्मणं तदनन्तरं धर्मस्य लक्षणं विधि निषेध एकः विकल्प समुच्चय उत्सर्ग अपवाद बाधा बाधा अभ्युच्चयादिमतः विधिः निषेधः विकल्पः समुच्चयः उत्सर्गः अपवादः बाधा अभ्युच्चयः एवं अष्टविध लक्षण युक्तस्य भगवतः धर्मस्य इदानीं ये सम्यक् आयाति ध्वनि? सम्यक् आयाति स्वामी। अच्छा, अष्टविधः विधिः निषेधः विकल्पः समुच्चयः उत्सर्गः अपवादः बाधः अभ्युच्चय इत्यादि मतः निखिल पुरुषार्थ रत्नाकरस्य परम प्रबोध साधनस्य तत्र परम प्रबोध साधनं कथं विचारादि तत्र समर्पकत्वम् अंतःकरण शुद्धि द्वारा मुख्ये ब्रह्म विचारे समर्पकत्वात् परम प्रबोध साधनत्वम् परम प्रबोध साधनस्य भगवतो धर्मस्य विचारानन्तरम् इति अथ शब्दार्थो निर्णीतः। अथ शब्दस्य अर्थः स्पष्टं जातम्? स्पष्टं जातं स्वामीजी। अतः शब्दो अयं वृत्तस्य हेतुभावो वर्तते। ननु पूर्ववृत्तस्य धर्मविचारस्य हेतुत्वम् अथ शब्देनैव द्योतितम्। तस्य नेतसामग्री रूपत्वाभावे पूर्ववृत्तत्वेन ग्रहणानुपपत्तेः अतो अयम् अतः शब्दो निरर्थक इत्याशंका निराकरणार्थत्वेन तत्साफल्यम् अभिप्रेत्य व्याचष्टे यत इति। तो अत्र हेतुभावः वृत्तस्य हेतुभावे वर्तते। अविदानीं शिवार्गमणिदीपिका अवलोक्यते। व्रह्यतण्डुलामपि निषेधेन जातमासीत् व्रह्यतण्डुलं। तत् यत् फलिके क्व आसीत्? नैऋतं सौर्यं चरुम् प्रणव विषयम् इति एतावता शिवत्वं साधितं ब्रह्मशब्दप्रयोगस्य। तस्मादेतत् ब्रह्मनामरूपमन्नं च जायत। तत्र कार्य यत्र क्वापि ब्रह्मशब्दप्रयोगः वर्तते श्रुतिषु तेन ब्रह्म एव इति न सिद्ध्यति, किन्तु तत्र कार्यब्रह्मणः ब्रह्म इति कार्यब्रह्म ब्रह्माणम् अभिप्रयन् ब्रह्मशब्दस्य प्रयोगः। अत्र तु परब्रह्मणः प्रतिपादकम् इति।
तो परब्रह्म भवति परब्रह्म, एकः कार्यब्रह्म, कारणब्रह्म, परब्रह्म एवं त्रिधा भवति। अव्यक्तात् अव्यक्ता अवच्छिन्नः भवति, अवच्छिन्नं भवति कार्यब्रह्म, अनवच्छिन्नं भवति कारणब्रह्म, और कार्यकारणभावातीतः भवति परब्रह्म। तत्र शिवस्य परब्रह्म भावम् अभिप्रयन् उक्तं परब्रह्मणः प्रतिपादकश्रुति प्रतिपादकम् उपनिषत् शास्त्रम्। इदानीं श्रुति इति पद इति स्थाने उपनिषद शास्त्रम् इति मुख्यं भवति इति प्रतिपाद्यते। ब्रह्म शब्द प्रवृत्ति निमित्त पौष्कल्या भावात्। तो कार्य ब्रह्मणि ब्रह्म शब्दस्य पौष्कल्य प्रवृत्ति निमित्त तत्र ब्रह्म शब्द प्रवृत्ति निवृत्ति पौष्कल्या भावः। तत्र बहुविधः अपि तत्र यत्र क्वापि ब्रह्म शब्दस्य उल्लेखः वर्तते तत्र कार्य ब्रह्म एव इति ज्ञातव्यम्। अस्मिन् तु परब्रह्म, शिवस्तु परं ब्रह्म, तत्पौष्कल्यस्य तत्रैव विश्रान्तिः। शिवस्य परब्रह्म रूपे न क्वापि कुत्रापि बाधा अपवादः वा। अतएव श्रूयते रतं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय विनमः। विश्वरूपाय वै नमो नमः। अत्र यः बहुधा मते विश्वरूप एव शिवपर्यायः। यह श्री रामस्वामी सलाजभाय विरूपाक्ष शब्दस्य शिवमेव मते यतो यत् हृदं सत्यं शिव इति पदं नास्ति। शिवपदं वर्तते विरूपाक्ष शब्दः। एव तत्र विश्वरूपं विरूपाक्षं किं हृदं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। अथर्वशिरसि च श्रूयते शिवथर्वशिरसि अथ कस्मादुच्यते परं ब्रह्म यस्मात् चार्यमाण एव बृहति ब्रह्म यति तस्मादुच्यते परब्रह्म। न च एतन्नाम निर्वचनं प्रणवविषयम् एव न तु शिवविषयम् इति शङ्कनीयम्। अत्र शङ्का उदेति शिवस्य स्कन्दपुराणे शिवस्य षोडशनामसु शिवस्य षोडश नाम्नां अथर्वोपनिषदि अथर्वशिरसि तत् येषाम् उल्लेखः वर्तते। तत्र एकैकस्य नाम्नः व्याख्या वर्तते। ओंकारः प्रणवोऽनन्त सर्वव्यापी तारक शुक्लं सूक्ष्मं वैद्युतं च परब्रह्म तथैव च एकश्चैकरुद्रश्च ईशानो भगवान् सदा महेश्वरो महादेवो प्रत्यगात्मा तथैव च एवं षोडश नाम्नाम् अथ कस्माच्यते ओंकारः परब्रह्म इत्यादिवत् एकैकस्य तत्र उल्लेखः अस्ति। तत्र प्रणवस्य नाम एव अत्र उल्लिखितम् इति शङ्का मा भूत् इति कृत्वा य ओंकारः स प्रणवो यः प्रणवः स सर्वव्यापी यः सर्वव्यापी सोऽनन्तः योऽनन्तः स तारं यत्तारं तत् सूक्ष्मं यः सूक्ष्मं तत् सूक्ष्मं यः सूक्ष्मं तद् वैद्युतं यद्वैद्युतं तत् परं ब्रह्म स एव एको रुद्रः स ईशानः स भगवान् महेश्वरः इति वचनात् प्रणवस्यापि प्रणवः वाचकः शिवः वाच्यः प्रणवः वाच्यः शिवः वाचकः वाच्यवाचकयोरभेदविवेक्षया प्रणव एव प्रणवस्य परत्वे सत्यपि शिवपरत्वम् अंजसैव सिद्ध्यति। स्पष्टं जातम्? तो वाच्यवाचकयोर्भेदो नात्यन्तं विद्यते। क्वचित् शिवपुराणोक्तरीत्या प्रणवनाम्नां निर्वचनस्यापि प्राक् प्रकृति शिव एव परिवसानात्। अतएव अथर्वशिखायामपि ओंकारः प्रलयः प्रणवः सर्वदेववेदयोनिः सर्ववाच्यं समुत्थरता तारो विष्णुर्ब्रह्म प्रकाशो विद्युद्व्यापी इति नाम्नां महादेवो वाच्यत्वेन दर्शितः। सकृदुच्चारितमात्र ऊर्ध्वमुन्नामयति तस्माद् ओंकार इत्यादिना। ओंकार इत्यस्मिन्
अवधातुः केषाञ्चिन्मते अवधातुः अवरक्षणे इत्यपि वर्तते। अवरक्षण क्वचित् सकृत् उच्चारितमात्रम् उन्नामयति। ये उच्चारः भवता कदाचित् स्मृतं स्यात् तन्त्रसार इत्यस्य अध्ययने अस्माभिः उच्चारः इति अधीतम्। शाक्तोपाये शाक्तोपाये उच्चारः वर्तते, तस्य मूल्यमपि श्रौतमेव तावत्। उच्चैश्चरति सकृत् उच्चारितमात्र, सकृत् उच्चारित कंद नाभि हृदय कंठ तालु आज्ञा ललाट रंध्र द्वादशांत पर्यन्तम् उच्चारणं भवति। ऊर्ध्वं यत् चरणं भवति प्राणस्य यद्वा वृत्तेः चैतन्यस्य तत् ऊर्ध्वम् उन्नामयति। तस्माद् ओंकार इत्यादिना व्यापनाद्व्यापी महादेव इत्यन्तेन तथा तदेव परम ब्रह्म तदेव ब्रह्म परमं कवीनाम् इत्यन्तेन प्रजापतेः परब्रह्म भावः यथा च नारायणं ब्रह्म इत्यन्तेन नारायणस्य तथा हिरण्यगर्भ शारिकाधिकरण हिरण्यगर्भ शारिकादि अधिकरणे स्थास्यति। अग्रे अग्रे ये त्रुटितं वर्तते भवतां पुस्तके अत्रापि त्रुटितमेव वर्तते। त्रुटितं वर्तते अधिकरणं स्थास्यति। नारायणं परं ब्रह्म इत्यन्तेन तथा हिरण्यगर्भ शारिकाधिकरणे स्थास्यति। हिरण्यगर्भे नारायणं परं ब्रह्म तत्त्वं नारायण परः। नारायण परं ब्रह्म नारायण परं ब्रह्म तत्त्वं नारायण तत्त्वं परः। नारायण परः तत्त्वं नारायण परो ध्याता ध्यान नारायण परः दृश्यते श्रूयते वा मम द्वैत्रं कृते नेट प्रॉब्लम
स्वाध्याय इति पदस्य मूर्धनि आयाति रामसलाहि महाभागा। जी जी स्वामी पद आया, सम्यक सम्यक आयाति आयाति अत्र स्वाध्याय पदस्य आयाति स्वामी। स्वाध्याय यत्र स्वाध्यायो ध्येतव्यः अत्र तप्य इति पदस्य यः स्वाध्याय विधिः तत्र केवलम् अधीतवेदस्य आम्रेडनम् एव स्वाध्याय इति प्रोक्तम्। आनुकूलीग्रहणम् अक्षर स्वामी पद अक्षरग्रहणम् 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 अर्थग्रहणम् और तात्पर्यग्रहणम् आहत्य अन्योन्यसमर्पकत्वेन जी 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 हाँ जी एकः पक्षः। द्वितीयः मोक्षशास्त्र श्रवणम्। जी जी मोक्षशास्त्राणाम् अध्ययनम् अपि स्वाध्यायपदेन गृह्यते। जी स्वामी पद तत्र येषां मते कर्मस्य समुच्चयः नास्ति, ते केवलं मोक्षशास्त्राणि अधीत्य अपि तेषां निर्वाहः भवति। जी जी अतएव श्रीकण्ठाचार्येण परब्रह्मणः पुरुषार्थसारथस्य परब्रह्मणः प्रतिपादकम् उपनिषत्शास्त्रं विचारणीयम्। उपनिषत्शास्त्रं मोक्षशास्त्रम् एव। जी जी सत्यम। हृदं सत्यं परम ओंकार प्रणवनंत सर्वव्यापी च तारकं शुक्लं अत्र ब्रह्म किं हिरण्यगर्भ शारिकाधिकरणे स्थास्यति। नारायण परब्रह्म इत्यन्तेन नारायणस्य यथा हिरण्यगर्भ शारिकाधिकरणं कश्चित् वर्तते तत्र तत्र हिरण्यगर्भ नारायण इत्यादीनाम् अपि परब्रह्मणि एव परब्रह्म एव परब्रह्म प्रतिपादकत्वम् एव नारायणस्यापि। एवं ब्रह्म प्रतिपादकस्य वेदान्तभागस्य यद् विचारणीयत्वं ब्रह्म जिज्ञासेति सूत्रशेषलब्धं दर्शितं तद्गतं धर्मविचारानन्तर्यं मोक्षार्थं दर्शयन् धर्मं द्वादशलक्षणी प्रतिपाद्यैः प्रमेय विशेष ओम तत्सद्ब्रह्मणे नमः। आ जाओ इसी में बैठ जाओ, आ जाओ। द्वादशलक्षणीय प्रतिपाद्यैः प्रमेय विशेषैर विषयनष्टि तन्नियोगा। तो यस्य अनन्तरं ब्रह्म विचारणीयं तस्य धर्मस्य निरूपणे अग्रिमः भागः प्रवृत्तम्। ये स्वामी जी हमारे हैं। तन्नियोग रूप इत्यादिभिः सप्तभिर्विशेषणैः अत्र तन्नियोगः एकः सप्तन्नियोगः रूपचोदनालक्षण तदाराधन विशेष साधन रूप तदाराधन साधन रूप अन्यत् किमासीत् तदाराधन साधन रूप तत्तत् अर्थवाद अर्थवाद प्रकाशित प्राशस्त्य विलासः श्रुत्यादि संपादित सकलांग पुंखितस्य स्वप्रमाणानुगुण श्रुति स्मृति पुराण इतिहास पुराणादि अभियुक्त सूक्ति संदर्भ कृतो ब्रह्मणस्य अभियुक्त सूक्ति कृतो ब्रह्मणस्य नाम यत्र ये भागवते वर्तते श्रीमद्भागवते वेदोक्तं नाचरे जातु स्वयमज्ञो विजितेन्द्रियः। तत्र वेदार्थे अभियुक्त सूक्ति संदर्भ इत्यपि उपब्रह्मण हेतु। साधारणतया तो इतिहास पुराणाभ्यां वेदार्थम उपब्रह्मयेत् इत्येव प्रसिद्धम्। विधि निषेध विकल्प समुच्चय उत्सर्गापवाद बाधयुक्तिमतः निखिल पुरुषार्थ साधकस्य निखिल पुरुषार्थ रत्नाकरस्य परम प्रबोधनस्य एवं सप्तविध लक्षणस्य धर्मस्य भगवतो धर्मस्य विचारानन्तरम् इति अथ शब्दार्थो निर्णीतः। तो अत्र येषां श्रीकण्ठाचार्य मते धर्मस्य अवश्यमेव विचार्यत्वं भवति यतो हि तद्द्वारेणैव अन्तःकरणशुद्धिः चित्तैकाग्रता भवति तदनन्तरं भवति ब्रह्मविचारे योग्यता। तो एवं
प्रमाण स्वरूप साधन फलैर्धर्मस्य विचारं प्रतिज्ञाय प्रथमाध्याये तस्मिन् प्रमाणं निरूपितम्। कस्मिन्? मीमांसायाः प्रथमे अध्याये धर्मस्य विचारं प्रतिज्ञाय यथा तो धर्म जिज्ञासा इति प्रतिज्ञाय प्रथमाध्याये तस्मिन् प्रमाणं। तत्र प्रथमाध्यायस्य इदानीं तस्य संक्षेपः वर्तते। ये भवता लौगाक्षी भास्कर इत्यादि ग्रन्थेभ्यः यदि पूर्वमेव ज्ञातं तर्हि नैवेद्येष्यामः, यद्वा पुनरावृत्त्यर्थं मध्येष्यामः। तथा न स्वामी महाभाग अध्येयं न वा? अत्र मीमांसाशास्त्रस्य संक्षेपः वर्तते। मम ध्वनि आयाति दिवाकर जी? आयाति स्वामी चरण आयाति। इतः अग्रे मीमांसाशास्त्रस्य संक्षेपः वर्तते। 3-4 पृष्ठे तत् भवता पठ्यते कृष्णन् महाभाग। सप्तभिर्विशेषणैः तथा हि कर्ममीमांसायाम् अथा तो धर्मजिज्ञासा इति सूत्रेण प्रमाणरूप साधनफलैः धर्मस्य विचारं प्रतिज्ञाय अग्रे पठ्यताम्। कृष्ण महाभाग प्रतिज्ञाय प्रथमाध्याये तस्मिन् प्रमाणं निरूपितम्। तत्र प्रथमपादे साक्षात् धर्मे प्रमाणभूतायाः चोदनायाः पौरुषेयत्वाद्य प्रामाण्य हेतु शंका निराकरण पूर्वकं तत्र प्रामाण्यम् उत्पादितम्। द्वितीयपादे अर्थवादमन्त्रयोः विध्यपेक्षित द्रव्यदेवतादि स्तुत्यनुष्ठेयार्थ स्मृति समर्पकतया तृतीयपादे मन्वाद्याप्त प्रणीत वेदादि विरुद्ध स्मृत्यादीनां मूलवेदान् मूलवेद अनुपापकतया चतुर्थपादे अग्निहोत्रं जुहोति शेनेन विचरन्येत इत्यादि वाक्यागतानाम् अग्निहोत्रादिफलानां नाम्ना कर्मभेदः नाम्ना परमादिदेशः नाम्ना दूरस्थस्य अनुवादः इत्यादि प्रयोजनवत्या कर्मणामान्यम् उपपादितम्। ये मन्वादि आप्तप्रणीत वेदादि विरुद्ध स्मृत्यादीनाम् अत्र मन्वादीनाम् एकः प्रश्नः आसीत् प्रश्नपत्रे शास्त्रीकक्षायां वेदांत शास्त्रीकक्षायां। तत्र मन्वादि आप्त प्रणीत स्मृतीनाम् आप्तत्वं वेदादिवत्। मन्वादि आप्त प्रणीत स्मृत्यादीनां मन्वादि प्रणीत स्मृतीनाम् आपतत्वं वेदादिवत् अपौरुषेयत्वात् अस्मिन् वाक्ये दूषणं मनुद्य शोध्यता। मीमांसकानां मते स्मृति प्रमाणं न मन्यते वा? रामसलाई महाभाग मीमांसकानां मते स्मृतयः प्रमाणानि सन्ति न वा? परतः प्रमाण तत्तु कुलत्वात् प्रामाण्यमस्ति सम्पदः। मनवादि आप्तप्रणीत वेदादि विरुद्ध स्मृत्यादीनां दृष्ट निबन्धनाः। अच्छा, मूल वेदानुमापकतया चतुर्थपादे एवं प्रथमे पादे किं निरूपितम् इति एतावता संक्षेपेण प्रोक्तम्। एवं प्रमाण सिद्धस्य धर्मस्य परस्पर एका कारिका अस्ति स्मृतयो बहुरूपास्य दृष्टादृष्ट निबन्धनाः तमेवासित लिंगेभ्यः वेद विधिभिः प्रकल्पिता इति। वेदानुकूल्यं चेत् तर्हि प्रामाण्यम्, अन्यथा नास्ति प्रामाण्यं। नहीं तो एकस्मिन्नेव यथा मानवे मनुस्मृति इत्यस्मिन् एकस्मिन्नेव वेद विरुद्धम और वेदानुकूलत्वं वा किम् एकस्मिन्नेव
शास्त्रे सम्भाव्यते दृष्टादृष्टनिबन्धना इति न संभाव्यते न सम्भाव्यते। न संभाव्यते स्वामिपद। मनुवाद्या इति प्रोक्तम् अस्मिन् शिवार्गमणिदीपिकायां। मनुवाद्या इत्येव केषाञ्चित् तु शङ्खलिखितप्रवृत्तीनां शङ्खलिखित इत्यादीनाम् एकान्ततः वेदविरुद्धत्वम् एव भवति। तेषां प्रामाण्यं नास्ति। शङ्खलिखितस्मृतिः वैशेषिकमतानुसारी वर्तते। वैशेषिकाश्च अर्धवैनाशिका। जी जी अर्धवैनाशिका बौद्धादयः। बौद्धाः पूर्णवैनाशिकाः, वैशेषिका अर्धवैनाशिका। तो तेषां तंत्रानुसारी स्मृतीनां तु अस्त्येव तावत् वेद विरुद्ध। अच्छा अच्छा, मनवाद्या प्रणीत वेद अविरुद्ध स्मृत्यादीनां मूल वेदानुमापकतया चतुर्थ पादे तु तृतीय पादे मीमांसितम्। सत्यं स्वामिपद, एतदेव ये पाठे कश्चित् प्रमादः जातः। मनवादि आप्तप्रणीत वेदा विरुद्ध स्मृत्यादीनां। जी स्वामिपद। तो वेदा विरुद्ध इति वचनेन वेद विरुद्धापि स्मृतयः सन्ति इत्यविभङ्ग्या सूच्यते। सन्ति शङ्खस्मृतयः शङ्खादिस्मृतयः सन्त्येव, शङ्ख देवलादीनां। अग्रे पठ्यतां भगवन्। चतुर्थ पादे अच्छा, ये एवं प्रमाण सिद्धस्य धर्मस्य परस्पर भिन्नं स्वरूपं द्वितीयाध्याये निरूपितम्। तत्र कृष्णन जी, कृष्णन महाभागा, समझे समीचीनं वर्तते। वर्तते। चतुर्थपादे अग्निहोत्रं जुहोति शेनेनाभिचरन् यजेते इत्यादि विधिवाक्यगतानां अग्निहोत्रादिपदानां नाम्ना कर्मभेदः नाम्ना धर्मातिदेश नाम्ना दूरस्थस्यानुवाद इत्यादि प्रयोजनवत्या कर्मनामतया तत्र प्रामाण्यम् उपपादितम्। एवं प्रमाणसिद्धस्य धर्मस्य परस्परभिन्नं स्वरूपं द्वितीयाध्याये निरूपितं। तत्र यजति ददाति जुहोति इति चोदनासु यज्ञादि धातु भेदरूपेण शब्दान्तरेण यागदान होमानां भेदः समिधो यजति तनूनपादं यजति इत्यादि विधिषु यजतीति पंचकृत्वोऽभ्यासेन अविशेष पुनःश्रुतिरूपेण प्रयाजानां भेदः सप्तदश प्राजापत्यान् पशून् आलभेतेति इत्यत्र द्रव्यदेवता संबन्धभेदिन्या सप्तदश संख्यया तदनुमेय यागानां भेदः अधीश ज्योतिरित्यादि वाक्येषु ज्योतिरादीनां अधेयैस्तन्नामक यागानां प्रकृत ज्योतिरादि नामक यागानां एवं ज्योतिरादि नामधेयैः तन्नामक यागानां प्रकृत ज्योतिष्टोमाद्भेदः तप्ते पयसी दध्यानयति सा वैश्वदेव्याभिक्षा वाजिभ्यो वाजिनमित्यत्र आम भिक्षारूप गुणान्तरावरुद्धे यागे निवेशम अलभमानेन वाजिनगुणेन वाजिनयागस्य यागाद्भेदः वाजिनयागस्यामिक्षा यागाद्भेदः प्रकरणान्तरेण नित्याग्निहोत्रवान् मासाग्निहोत्रस्य भेद इत्येवं द्वितीयाध्याये कर्मभेद सापवाद प्रपञ्चितः। तृतीयाध्याये प्रपञ्चितः। तृतीयाध्याये भिन्नानां कर्मणां श्रुतिलिङ्गादिभिः प्रमाणैः शेषतेषि भावो निरूपितः। तत्र निरपेक्ष शब्दश्रुतिः सा त्रिविधा विधात्री अभिधात्री विनियोक्त्री च लिंगादिश्रुतिर्विधात्री इंद्रादिश्रुतिरभिधात्री विनियोक्त्री त्वेक प्रत्यय रूपा एकपद रूपा विभक्ति रूपेति त्रिविधा। तत्राद्या पशुना यजेते इति तृतीया। सा हि सोक्तकरणकारकं प्रति सोक्तैकत्व संख्याया शेषत्वम् उपगमयति। द्वितीया यजेते इति पदम्
तेन प्रत्ययोक्तभावानां प्रति प्रकृत्युक्तयागस्य शेषता उपनीयते। तृतीया शेषित्वबोधिका शेषत्वबोधिकेति द्विविधा। व्रीहीन् प्रोक्षतीत्यादिषु द्वितीया व्रीह्यादीनां प्रोक्षणादिक्रियां प्रति ईप्सिततमत्वरूपशेषित्वबोधिका। क्रीते सोमे मैत्रावरुणाय दण्डं परेच्छति चतुर्थी श्रुति मैत्रावरुणस्य प्रधानक्रियेप्सिततमेन कर्मणाभिप्रेयमाणत्वरूपशेषित्वबोधिका। हरुणया क्रीणातीत्यत्र क्रयभावानां प्रत्यारुणस्य चात्वालान् मृदमाहरतीत्यत्र मृदाहरणक्रियां प्रति चात्वलस्य वेद्यां हविष्या साधयतीत्यत्र हविरासाधनक्रियां प्रति वेद्यास्य तृतीया पंचमी सप्तम्यः शेषत्वबोधिकाः। षष्ठी तु क्वचित् दध्नेन्द्रियकामस्य जुहुया इत्यादौ शेषित्वबोधिका, यजमानस्य याज्येत्यादौ शेषत्वबोधिका च। संबन्धमात्रेण शिष्टायाः षष्ठ्या योग्यतानुसारेण उभयथापि पर्यवसान संभवात्। वस्तु सामर्थ्य लिंगम तत् विविधं शब्द सामर्थ्यम अर्थ सामर्थ्यं च। तत्र बहिर्देवसदनं दामिति मंत्रस्य लवन प्रकाशन सामर्थ्य रूपालिंगाल लवन शेषता स्वधितिना वद्येति स्रुवेणा वद्यति हस्तेना वद्यतीत्य अवदान अवदान सामान्य साधनत्वेन श्रुतीनां स्वधित्यादीनां तत्तस्सामर्थ्यादि रूपलिंगात् विशिष्य मांस द्रव्य पुरोडाशाद्यवदानेषु शेषता। शेषित्वस्य शेषत्वस्य वा बोधिकतया श्रुत्या रहितः पदसमभिव्याहारो वाक्यम्। यथा अग्निहोत्रं जुह्यात् स्वर्गकाम इति, यथा वा मैत्रावरुणः प्रैष्यति चान्याः चेति। न हि यागभावानां प्रति स्वर्गकामस्य भाव्यत्वेन शेषित्वबोधिका द्वितीयादिश्रुतिः प्रैषानुवचनं प्रति मैत्रावरुणस्य कर्तृत्वेन शेषित्वबोधिका तृतीया श्रुतिर्वास्ति। प्रथमा तु प्रातिपदिकार्थमात्रेण विशिष्टा, अतः पद समभिव्याहार रूपेण वाक्येनात्र शेषशेषी भावबोधः। विधिवाक्यतः कर्तृत्वेन अवगतस्य केन प्रकारेण कर्तव्यम् इति विशिष्य आज्ञा कर्तव्यमिति पदसमभिव्याहार रूपेण वाक्येन शेषशेषि भावबोधः विधिवाक्यतः कर्तव्यत्वेनावगतस्य केन प्रकारेण कर्तव्यम् इति विशिष्य आज्ञायमानस्य इति कर्तव्यताकांक्षा प्रकरणं तद्विधम्। महाप्रकरणम् अवान्तर प्रकरणं चेति तत्राद्येन दर्शपूर्णमासादिकं प्रति प्रयाजादीनां द्वितीयेन प्रयाजादिकं प्रत्यभिक्रमणादीनां च तत्सन्निधि समाम्नातानां शेषता स्थानं द्विविधं यथासंख्यं सन्निधिश्च। तत्राद्येन दब्धिरस्य दब्धो भूयासमिति मंत्रस्य आग्नेयाग्निशोमीय मंत्रद्वय मध्याम्नातस्य आग्नेयाग्निशोमीय यागद्वयम् अध्यानुष्ठेयोपांशुयाग शेषता। सन्निधिस्तु आम्नान सन्निधिः अनुष्ठान सन्निधिरिति द्विविधा। आद्येन शुन्धध्वन्देव्याय कर्मणे देवयज्ञाय इति मंत्रस्य आम्नान सन्निधिना शुन्धध्वं देव्याय कर्मणे देवयज्ञाय अनुष्ठान सन्निधि इत्यनेन इति मंत्रस्य अनुष्ठानसन्निधि इत्यनेन प्रकरण अवान्तर प्रकरण रहित सान्नाय्य पात्र प्रोक्षण विशेषता शेषता। द्वितीयेन पशुधर्माणाम् अग्निशोमीय पशुशेषता
समाख्या यौगिकौ यौगिक संज्ञा संज्ञा यौगिकी संज्ञा सा वैदिकी लौकिकी इति द्विविधा होतृचमस इति वैदिकसमाख्यया होतृश्चमसभक्षणं प्रत्याध्वर्यमिति याज्ञिकप्रसिद्धलौकिकसमाख्याय अध्वर्योः अवबाध अवघातादिकं च अवगादादिकं शेषत्वेन प्रतिकर्तृत्वेन शेष शेषत्व शुषत्वेवं शेषत्व शेषता इत्येवं शेषता शेषशेषभावः इत्येवं शेषशेषभावः तृतीयाध्याये प्रबञ्चितः एवं सिद्धशेषशेषिभावानां कर्मणां अनुष्ठान शक्तिरूपा प्रयुक्त चतुर्थे निरूपिता शेष्ये शेषं प्रयुङ्क्ते स्वद्वित्यर्थम् अनुष्ठापयति न तु अनिष्पाद्यपि नापि शेषणं प्रयुङ्क्ते अनेकशेषिसद्भावेऽपि प्रयुक्त्यस्यैवान्यत्र विनियोगः तत्र यत् प्रयुक्तस्य अन्यत्र विनियोगः स एव शेषं प्रयुङ्क्ते न तु शेष्यपि सन्नय्योऽपि एवञ्च तप्ते पयसि दध्या नयति इत्यादि वाक्ये विधीयमानस्य दध्यानयनस्य द्विकर्मकस्य कर्मान्तराकाङ्क्षायां सव्यव्याहृतं पयः कर्मान्तरत्वेन अविधीयमानं सप्तम्या अधिकरणत्वेन निर्देशात् प्रधानकर्मतया पर्यवस्यति इति प्रकृतप्रधानभूतपयपरामर्शिना तत्पदेन समानाधिकरण्येन निर्दिष्टतया पयोरूपत्वेन अवगतामिच्छैव शेषित्वा स्वशेषभूतं दध्यानयनम् अनुष्ठापयति न तु तदनु निष्पादि वाजिनम् अपि इति आमिक्षापचार एव पयोऽन्तरे दध्याननस्य प्रयुक्तिः न वाजिनोपचारे कृष्णविपाणया कण्डूयते चात्वारे शृंग हिरण्यशृंगेण तत्र यज्ञादिषु एकसप्ताहपर्यन्तं स्नानादिकं न क्रियते तत्र कण्डूयनं भवति पामः भवति तो नखेभ्यः न क्रियते कृष्णविषाणया कृष्णसारमृगस्य विषाणेन कण्डूयनं क्रियते कृष्णविषाणया कण्डूयते चात्वाले कृष्णविषाणां प्रास्यति कृष्णविषाणायाः कण्डूयन् प्रासनरूपक्रियाद्वयान्वये सत्यपि कृष्णविषाणा तृतीयया कण्डूयनं प्रतिशेषः प्रासनं द्वितीयया शेषिणी इति निवृत्तकण्डूयन प्रयोजनाया तस्याः तो एकस्तु कण्डूयनानन्तरं क्व स्थापनीयं चात्वाले अच्छा अग्रे द्वितीय शेषिणी अच्छा प्रासनात् पूर्वमुपचारे प्रासनं प्रति प्रासनात् पूर्वमुपचारे प्रासनार्थं पुनः कृष्णविषाणान्तरोपपादन प्रयुक्ति पुरोडाशकपालेन तुषानुपवति इत्यत्र पुरोडाशप्रयुक्तस्यैव कपालस्य तुषोपवापं प्रत्यपि शेषत्वेन विनियोगात् तत्र पुरोडाशो नास्ति न तत्र तुषोपवापार्थं कपालप्रयुक्तिः इत्येवं सापवादा प्रयुक्तिश्चतुर्थ्याध्याये प्रपञ्चिता एकप्रयोगान्तर्गतानाम् अङ्गप्रधानानाम् अनुष्ठानक्रमः पञ्चमाध्याये श्रुत्यादिभिर्निरूपितः तत्र अध्वर्युर्गृहपतिं दीक्षयित्वा ब्रह्माणं दीक्षयति इत्यादि श्रुत्या गृहपत्यादीनाम् उन्नेत्रान्तानां सप्तदशानां सत्र यजमानानां दीक्षाक्रमः अग्निहोत्रं जुहोति ययागुं पचति इत्यत्र होमद्रव्य निष्पत्त्यर्थ्य यवागुपाक प्रयोजन रूपेणार्थेन पाकहोमयोः क्रमः समिधो यजति इत्यादि विधिविहितानां प्रयाजानां विधिवाक्यपाठक्रमेण क्रमः वाजपेये प्राजापत्यानां पशूनां पदि पश्वावर्तनीये उपाकरण नियोजनादि
नियोजनादिषु निजनषु उपाकरणे यतः कुतश्चित् पशोः आरभ्य तत्र क्वचित् पशोः समापिते तेनैव प्रवृत्तिक्रमेण नियोजनादिक्रमः साध्यस्क्रे क्रतौ सह पशूना लभत इति श्रुत्या सवनीयस्थान एवाग्निशोमीय समनीयानुबन्धन समनीयबन्ध्य पशुत्रयस्यापि सहकर्तव्यता प्राप्तो सवनीयस्थानेन प्रथमं सवनीय पशोः अनन्तरम् अग्निशोमीयानुबन्ध्ययोः इति क्रमः दर्शे पुरोडाशासन् नाय्ययोः मुख्यक्रमेण प्रयाज शेषा विधारणक्रमः इत्येवं श्रुत्यर्थाभिक्रमः सापवाद प्रपञ्चितः। एवं द्वितीये उत्पत्तिविधि प्रमेयस्य कर्मभेदस्य तृतीये विनियोगविधि प्रमेयस्य शेषशेषिभावस्य चतुर्थपञ्चमयोः प्रयोगविधिप्रमेययोः प्रयुक्तिक्रमयोश्च निरूपानन्तरं षष्ठेऽधिकारविधिप्रमेयः फलसम्बन्धो निरूपितः। तत्र स्वर्गकामादिपदं विधिप्रयोजनभूतपुरुषप्रवृत्त्यपेक्षित फलविशेषान्वयपरं न तु चन्दनादिरूपयागादिद्रव्यसमर्पकं तच्च फलं स्वर्गकाम इत्याद्युद्देश्यगत लिङ्गविशेषस्य अविविक्तत्वात् स्त्रीणामपि अविशिष्टं वृद्धिकामा सत्रमासीरत् नित्या इत्यादौ एकैकस्य कृष्णं फलं न तु परिषद्गतं फलमित्येकैकस्य फलावयव इत्येवम् आदिरूपेणाधिकारः सापवादः षष्ठे प्रपञ्चितः। एवं विधिचतुष्टयप्रमेयात्मकोपदेशविचारे पूर्वषट्केन कृते ततः परमध्यायचतुष्टयेन अतिदेशविचारः। इत्थं कर्तव्यमित्युपदेशः तद्वत्कर्तव्यमित्यतिदेशः तत्र सप्तमाष्टमयोः वचननामधेयचोदकैः अतिदेशो निरूपितः। इषुनामके कृतौ कांश्चित् वैशेषिकान् धर्मान् विधायाम्नाथेन समानमितरच्छेनेति प्रत्यक्षवचनेन शेन वैशेषिकाङ्गानाम् इषायति देशः। मासमग्निहोत्रं जुहोति इत्यत्र नित्याग्निहोत्रेऽग्निदेवता सद्भावात् क्लुप्तशक्तिकेन तत्सादृश्य विधित्सया कौण्डपायिनामयने कर्मणि प्रयुक्तेन अग्निहोत्रनामधेयेन तस्मिन् नित्याग्निहोत्रधर्माणाम् अतिदेशस्य सापवादः सप्तमे पादत्रयेण निरूपितः। चतुर्थपादेन शौर्यं चरुं निर्वपेद इत्यादिषु अनुपदिष्टधर्मेषु प्रत्यक्षवचनस्य नाम्नश्चातिदेशकस्याभावेऽपि कुतश्चित् वैदिकात् कर्मणो धर्मप्रापकं वचनम् अस्ति इत्यनुमानिकवचनरूपेण चोदकेनातिदेशः सामान्यतो निरूपितः। अष्टमे तु कस्य कुतो धर्मप्राप्तिरित्याकाङ्क्षायां शब्दार्थगत सादृश्य विशेषलिंगादृष्टीनां दर्शपूर्णमासतो धर्मप्राप्तिः। अग्निशोमीय पशुतः पशूनां सवनीयादैकादशनीनां ज्योतिष्टोमात् सोमानां द्वादशाः दहर्गणानां गवां अयनात् संवत्सर सत्राणाम् इत्येवं रूपेण विशिष्य चोदकादिदेशः सापवादः प्रपञ्चितः। अतिदिष्टानां मंत्र साम संस्काराणां प्राकृत पदार्थ कार्यापन्न वैकृत पदार्थांतर संबंधेन अन्यथा अभाव रूप ऊहो नवमे चिंतितः। प्राकृत पदार्थ कार्यापत्ति प्रत्यक्षेणानुमानेन प्रत्यक्ष वचनावगत प्राकृत निवृत्त्यनुमित शब्देन प्रत्यक्ष वचनावगत लिंगोन्नीत निवृत्त्यनुमित शब्देन वावसीयते। नैवारश्चरुरित्यत्र प्राकृतव्रीहि कार्य हविर्निष्पादकत्वं प्रत्यक्षेण अवसीयते न तु नैवार इति तद्धितेन।
तस्येदमिति सम्बन्धसामान्ये अण् प्रत्ययविधानात् तस्यैह प्रकृति विकृति भाव रूप संबंध विशेष पर्यवसायित्व कल्पनायाः प्रत्यक्षाधीनत्वात् नैऋतं चरुं परिवृत्यै गृहे कृष्णानां व्रीहीणां नख निर्घन्नम् इत्यत्र श्रुतस्य नखस्य प्राकृतो लूखल मुसलकार्यापत्तिः न प्रत्यक्षेणावसीयते। उलूखल मुसलाभ्यां व्रीहीणाम् अवहननं निष्पद्यते नखेन तेषां निर्भेदनमिति प्रत्यक्षेण कार्य भेदस्यैव दर्शनात्। किन्तु अवहनेन निर्भेदनेनापि तुषविमोकात् तण्डुलनिष्पत्ति दर्शनेन प्राकृतावघातस्य उलूखल मुसलकार्यतायां तद्रूपं विवक्षितं तण्डुलनिष्पत्तिद्वारेण पूर्वोपयोगि क्रियात्वं निर्भेदनेपि समानम् इति तेन रूपेण अवहनन निर्भेदनयोः ऐक्यस्य उन्नेयत्वात् तत् कार्यापत्तिः अनुमानेन अवसीयते। परिधौ पशुं नियुञ्जीतेत्यत्र प्राकृतयूपकार्ये पशुनियोजने परिधेः विनियोगः प्रत्यक्षवचनेन अभिधीयते। न गिरागिरेति ब्रूयादैरङ्कृतोद्गेय इत्यत्र गिरागिरोक्ति प्रतिषेध अवगतया गिरापद निवृत्त्या तत्कार्यस्य साधनापेक्षत्वात् अवगमात् तत्कार्यवाचिपदम् अनुमाय गिरापद कार्यार्थमैरं कृत्वोद्गेयम् इत्येवं रूपेण निष्पादितेन वाक्येन गिरापदस्यावसीयते। यस्योभयं हविरार्तिमार्चेत ऐन्द्रं पंचशरावमोदनं निर्वपेत इत्यत्र पंचशराव द्रव्यकस्य यागस्य दर्शकार्यापत्तो दर्शनिवृत्तिर्न प्रत्यक्षवचनात् अवगम्यते किन्तु द्रव्य विनाशात् अवगम्यते। तन्निवृत्तौ तत्कार्यस्य साधनापेक्षायां तद्वाचिपदम् अनुमाय दर्शकार्यार्थम् ऐन्द्रं पंचशरावमोदनं निर्वपेदिति श्रुतानुमितैक देश निष्पाद्येन वाक्येन पंचशरावयागस्य दर्शकार्यापत्तिः अवसीयते। सप्रत्यामनेत् स्यानादिति षष्ठाध्यायाधिकरणपूर्वपक्षरीत्या इदम् उदाहरणं। सिद्धान्ते तु द्रव्यापचारे द्रव्यान्तरानयनेन दर्शनिष्पत्तेः न तत् निवृत्त्युन्नयनम् अस्ति उदाहरणान्तरम् अन्वेषणीयम्। एवं कार्यापत्या व्रीहिधर्माणाम् अवघातादीनां निवारेषु उलूखलमुसलधर्माणां प्रोक्षणादीनां नखे यूपधर्माणां परिव्याणादीनां परिधौ चोह संस्कारोह गिरापद गीति क्रियाया गिरापदे तुः सामोह दर्शधर्माणां तु सिद्धान्ते नास्त्यौह। पंचशरावयागे मंत्रोः स्पष्टविधः क्वचित् प्रकृतिमात्रम् उद्बुध्यते। यथा अग्नये जुष्टन्नर्पवामि इत्यत्र अग्निपदस्थाने सौर्यचरौ सूर्यायेपि क्वचित् लिंगमात्रम् ऊह्यते। यथा वस्वसि रुद्रासीत् एकाहनि वस्वसि रुद्रासीत् एकासीय मंत्रे विकृति विशेषविहितं सोमकरणं वत्सतरं प्राप्ते वसुरसि रुद्रोसीति क्वचित् वचन मात्रम् ऊह्यते। यथा छागस्य वपायामेधस इति मंत्रे प्राजापत्यपशून् प्राप्ते छागानामिति क्वचित् प्रकृतिर्लिङ्गं चोह्यते। यथा अग्नये जुष्टं इत्यादि इति आदित्यचरुं प्राप्ते मंत्रे आदित्ये जुष्टं इति क्वचित् प्रकृतिर्वचनं च ऊह्यते। यथा तस्मिन्नेव मंत्रे वैश्वदेवं चरुं प्राप्ते विश्वेभ्यो देवेभ्य इति क्वचिल्लिङ्गं वचनं च ऊह्यते। यथा प्रास्मा अग्निं भरते इति मंत्रे माह्ला आलभेतेति
विहितान् पशून् प्राप्ते प्राप्यो निमिति क्वचित् त्रीण्यपि ऊह्यन्ते यथा आपो देवीरिति मन्त्रे आज्य प्रोक्षणमिति समारोत्रचरो विहितं घृतं प्राप्ते घृतदेवेति क्वचित् सकलस्य पदस्य अभ्यासरूप ऊहः यथा एकथास्य त्वचमार्च्छता इति मन्त्रे पशुगणं प्राप्ते एकथै कथेति एवमूहः सापवादो नवमे प्रपञ्चितः एवम् आदिदेशिकपदार्थगतरूपान्तरात्मको निरूपणानन्तरं तन्निवृत्त्यात्मको बाधो दशमे निरूपितः निवृत्तिश्च कस्यचित् क्वचिदतिदेशवाक्यप्रवृत्तिकाले प्रकृतौ अविज्ञातत्वेन तद्ग्राह्यत्वा संभवात् यथा दर्शपूर्णमासाङ्गभूतायाम् आरम्भणीयायाः न दर्शपूर्णमासयोः आरम्भणीया अङ्गमिति विज्ञाता येन सापि अतिदेशवाक्येन गृह्येत अतिदेशवाक्येन गृह्येत कस्यचित् अतिदेशवाक्यप्रवृत्तिकाले प्रकृतो विज्ञातस्यापि असम्भवात् निवृत्तिः यथा पवमान इष्टौ अग्निहोत्र हवण्याः अग्निहोत्रं हुतं साग्निहोत्राहवणी प्रकृतावग्निहोत्रहवण्या हवींषि निर्भवति इति निर्वापकरणत्वेन ग्राह्येति स्थितं न च पवमानेष्टि समये अग्निहोत्रं हुतं क्वचित् लोपान् निवृत्तिः तत्र द्वारलोपः क्वचित् द्वारत्वाभिमतस्य स्वतः सिद्धतया यथा कृष्णलेषु अवघातद्वारस्य वैतुष्यस्य स्वतः सिद्धतया अवघातस्य निवृत्तिः क्वचित् पूर्वसिद्धतया यथा खलेवालीयो भवति इत्यत्र खलेवाल्या प्रागेव चित्वा तक्षणेन लक्ष्मीकृत्य निखातायाः छेदनदक्षिणोच्चरयाणानां निवृत्तिः क्वचित् द्वारसम्पादना शक्त्या यथा पीडाभक्षणार्थेषु अविधारणजन्योपकारस्य स्वादिं न सम्पादयितुं अशक्यत्वात् अविधारणनिवृत्तिः क्वचित् सिद्धशेषविरोधा निवृत्तिः यथा परिणदक्षिणादिरूपे वत्से क्या हुआ अच्छा என்னடா இது சரி அந்த நான் இங்க நான் விட்டுட்டேன் அந்த இது எல்லாம் என்ன அவர் விட்டுருக்காரு நான் இங்க எதுவும் பார்த்தேன் இது அவர் தான் போயிட்டார் श्रीराम क्वचिदुक्त पदार्थ विरोधा तन्निवृत्ति श्रीराम வேண்டாம்